श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणम् तृतीय स्कन्धः अथ प्रथमोऽध्यायः। श्रीशुक उवाच एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल क्षत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहं वृद्धिमत्। श्रीशुक उवाच एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल क्षत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहं वृद्धिमत्। यद्वा अयं मन्द्रकृद्वो भगवान् अखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेशात्मसात्कृतम्। राजोवाच कुत्र क्षत्तुर्भगवता मैत्रेयेणास संगमः कदा वा सह संवादः एतत् वर्णयनः प्रभो। न ह्यल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसि प्रश्नः साधुवादोपबृंहितः। सूत उवाच स एवं ऋषिवर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयताम् इति। श्रीशुक उवाच यदा तु राजा स्वसुतान् साधून् पुष्णन् अधर्मेण विनष्टदृष्टिः भ्रातुर्यविष्ठस्य सुतान् विबन्धून् प्रवेश्य लाक्षाभवने ददाह। यदा सभायां कुरुदेवदेव्याः केशाभिमर्शम् सुतकर्मगर्ह्यम् न वारयामास नृपस्नुषायाः स्वाश्रैर्हरन्त्याः कुचकुङ्कुमानि। द्यूते त्वधर्मेण जितस्य साधोः सत्यावलम्बस्य वनागतस्य न याचतोदात् समयेन दायम् तमोजुषाणो यदजातशत्रोः। यदा च पार्थप्रहितः सभायाम् जगद्गुरुर्यानि जगाद कृष्णः न तानि पुंसाम् अमृतायनानि राजोरुमेनेक्षत पुण्यलेशः। यदोपहूतो भवनम् प्रविष्टः मन्त्राय पृष्टः किल पूर्वजेन अथाह तन्मन्द्रदृशाम् वरीयान् यन्मन्त्रिणो वैदुरिकम् वदन्ति। अजातशत्रोः प्रतियच्छदायम् तितिक्षतो दुर्विषहम् तवागः सहानुजो यत्र वृकोदराहिः स्वसन्रुषाय त्वमलम् बिभेषि। पार्थांस्तु देवो भगवान् मुकुन्दः गृहीतवान् स क्षितिदेवदेवः आस्ते स्वपुर्याम् यदुदेवदेवः विनिर्जिताशेषनृदेवदेवः। स एष दोषः पुरुषद्विडास्ते गृहान् प्रविष्टोऽयम् अपत्यमत्या पुष्णासि कृष्णाद्विमुखो गतश्रीः त्यजाश्वशैवम् कुलकौशलाय। इत्यूचिवांस्तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण असत्कृत सत्स्पृहणीयशीलः क्षत्ता सकर्णानुजसौबलेन। कयेन मत्रोपजुहावजिह्मम् दास्यात्सुतम् यद्बलिनैव पुष्टः तस्मिन् प्रतीपः परकृत्य आस्ते निर्वास्यताम् आशुपुराश्वसानः। स इत्थमत्युल्बणकर्णबाणैः भ्रातुः पुरो मर्मसु ताडितोऽपि स्वयम् धनुर्द्वारि निधाय मायाम् गतव्यथो यादुरुमानयानः। स निर्गतः कौरव पुण्यलब्धः गजाह्वयात् तीर्थपदः पदानि अन्वाक्रमत् पुण्यचिकीर्षयोर्व्याम् स्वधिष्ठितो यानि सहस्रमूर्तिः। पुरेषु पुण्योपवनाद्रिकुञ्जेषु अपङ्गतो येषु सरित्सरस्सु अनन्दलिङ्गैः समलङ्कृतेषु चचार तीर्थायतनेष्वनन्यः। गाम् पर्यटन्मेध्य विविक्तवृत्तिः सदा प्लुतोऽधः शयनोऽवधूतः
अलक्षितस्वैरवधूतवेषः व्रतानि चेरे हरितोषणानि इत्थम् व्रजन् भारतमेव वर्षम् कालेन यावद्गतवान् प्रभासम् तावच्छशास क्षितिम् एकचक्राम् एकातपत्रामजितेन पार्थः तत्राथ शुश्राव सुहृद् विनष्टिम् वनम् यथा वेणुजवन्नि संश्रयम् संस्पर्धया दग्धमथानुशोचन् सरस्वतीम् प्रत्यगियाय तूष्णीम् तस्याम् त्रितस्योशनसो मनोश्च पृथोरथाग्नेरसितस्य वायोः तीर्थम् सुदासस्य गवाम् गुहस्य यच्छ्राद्धदेवस्य स आसिषेवे अन्यानि चेह द्विजदेवदेवैः कृतानि नानायतनानि विष्णोः प्रत्यङ्गमुख्याङ्गितमन्दिराणि यद्दर्शनात् कृष्णमनुस्मरन्ति तदस्त्वतिव्रज्य सुराष्ट्रमृद्धम् सौवीरमत्स्यान् कुरुजाङ्गलांश्च कालेन तावद्यमुनामुपेत्य तत्रोद्धवम् भागवतम् ददर्श स वासुदेवानुचरम् प्रशान्तम् बृहस्पतेः प्राक्तनयम् प्रतीतम् आलिङ्ग्य गाढम् प्रणयेन भद्रम् स्वानामपृच्छत् भगवत्प्रजानाम् कच्चित् पुराणौ पुरुषौ स्वनाभ्य पात्मानुवृत्तेः किलावतीर्णौ आसात उर्व्याः कुशलम् विधाय कृतक्षणौ कुशलम् शूरगेहे कच्चित् कुरूणाम् परमः सुहृन्नः भामः स आस्ते सुखमङ्गशौरिः यो वै स्वश्रीणाम् पितृवद्ददाति वरान् वदान्यो वरतर्पणेन कच्चित् वरूथाधिपतिर्यदूनाम् प्रद्युम्न आस्ते सुखमङ्गवीरः यम् रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादिसर्गे कच्चित् सुखम् सात्वत वृष्णिभोज दाशार्हकाणामधिपः स आस्ते यमभ्यषिञ्जत् शतपत्रनेत्रः नृपासनाशाम् परिहृत्य दूरात् कच्चिद्धरेत् सौम्यसुतः सदृक्ष आस्ते ग्रणीरथिनाम् साधु साम्बः असूतयम् जाम्बवती व्रताढ्या देवम् गुहम् योऽम्बिकया धृतोऽग्रे क्षेमम् स कच्चित् युयुधान आस्ते यः फाल्गुनाल्लब्धधनुरहस्यः लेफेञ्जसाथोक्षज सेवयैव गतिम् तदीयाम् यदिभिर्दुरापाम् कच्चिद्बुध स्वस्त्यनमीव आस्ते स्वफल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्गितमार्गपांसुषु अचेष्टत प्रेम विभिन्न धैर्यः कच्चिच्छिवम् देवक भोजपुत्र्या विष्णुप्रजाया इव देवमातुः या वै स्वगर्भेण दधार देवम् त्रयी यथा यज्ञवितानमर्थम् अपि स्विदास्ते भगवान् सुखम् वः यः सात्वताम् कामदुघो निरुद्धः यमामनन्ति स्मः शब्दयोनिम् मनोमयम् सत्त्वतुरीयतत्त्वम् अपि स्विदन्ये च निजात्मदैवम् अनन्यवृत्त्या समनुव्रताये हृदीग सत्यात्मज चारुदेष्ण गदादय स्वस्ति चरन्ति सौम्य अपि स्वदोर्भ्याम् विजयाच्युताभ्याम् धर्मेण धर्मः परिपाति सेतुम् दुर्योधनोऽतप्यदयत्सभायाम् साम्राज्यलक्ष्म्या विजयानुवृत्त्या किम् वा कृदाघेष्वघमत्यमर्षि भीमो हि वद्दीर्घतमम् व्यमुञ्चत् यस्याङ्घ्रिपादम् रणभूर्णसेः मार्गम् गदायाश्चरतो विचित्रम् कच्चिद्यशोधारथयूथपानाम् गाण्डीव धन्वो परदारिरास्ते अलक्षितो यच्छरकूटगूढः मायाकिरातो गिरिशस्तुतोष यमावुतस्वित्तनयौ पृथायाः पार्थैर्वृतौ पक्ष्मभिरक्षिणीव रेमात उद्दाय मृधे स्वरिक्थम् परात् सुपर्णाविव वज्रिवक्त्रात्
अहो पृथापि ध्रियतेर्भकार्थे राजर्षिवर्येण विनापितेन यस्त्वेकवीरोऽधिरथो विजिग्ये धनुर्द्वितीयः ककुभश्चतस्रः सौम्यानुशोचेतमथ पतन्तम् भ्रात्रे परेताय विदुद्रुहेयः निर्यापितो येन सुहृत्स्वपुर्या अहम् स्वपुत्रान् समनुव्रतेन सोऽहम् हरिर्मर्त्यविडम्बनेन दृशो नृणाम् चालयतो विधातुः नान्योपलक्ष्यः पदवीम् प्रसादात् चरामि पश्यन् गतविस्मयोऽत्र नूनम् नृपाणाम् त्रिमदोत्पथानाम् महीम् मुहुश्चालयताम् च मोभिः वधात् प्रपन्नार्तिजिहीर्षयेषोऽप्युपैक्षदाखम् भगवान् कुरूणाम् अजस्य जन्मोत्पथनाशनाय कर्माण्यकर्तुर्ग्रहणाय पुंसाम् नन्वन्यथा कोर्हति देहयोगम् परो गुणानाम् उत कर्मतन्त्रम् तस्य प्रपन्नाखिललोकपानाम् अवस्थितानाम् अनुशासने स्वे अर्थाय जातस्य यदुष्वजस्य वार्ताम् सखे कीर्तय तीर्थकीर्तेः तस्य प्रपन्नाखिललोकपानाम् अवस्थितानाम् अनुशासने स्वे अर्थाय जातस्य यदुष्वजस्य वार्ताम् सखे कीर्तय तीर्थकीर्तेः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् तृतीयस्कन्धे विदुरोद्धव संवादे प्रथमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम् गोविन्द गोविन्द।